गुरु प्रतिपदा विशेष दत्तात्रेय नाम स्तोत्रम् श्री गणेशाय नमः। प्रथमस्तु महायोगी द्वितीयः प्रभुरीश्वरः तृतीयश्च त्रिमूर्तिश्च चतुर्थो ज्ञानसागरः पञ्चमो ज्ञानविज्ञानम् षष्ठस्यात् सर्वमङ्गलम् सप्तमो पुण्डरीकाक्षो अष्टमो देववल्लभः नवमो नन्ददेवेशो दशमो नन्ददायकः एकादशो महारुद्र द्वादशो करुणाकरः एतानि द्वादश नामानि दत्तात्रेय महात्मनः मन्त्रराजेति विख्यातं दत्तात्रेय हरः परः क्षयोपस्मारकुष्ठादि तापज्वरनिवारणं राजद्वारे पथे घोरे संग्रामे शुजलान्तरे गिरे गृहान्तरे रण्ये व्याघ्रचोरभयादिषु आवर्तने सहस्रेषु लभन्ते वाञ्छितं फलं त्रिकालं यः पठे नित्यं मोक्षसिद्धिमवाप्नुयात् दत्तात्रेय सदा रक्षेत् यशः सत्यं न संशयः विद्यार्थी लभते विद्यां रोगी रोगात् प्रमुच्यते अपुत्रो लभते पुत्रं दरिद्री लभते धनम् अभार्यो लभते भार्यां सुखार्थी लभते सुखं मुच्यते सर्वपापेभ्यो सर्वत्र विजयी भवेत्।